नमस्कार मित्राणि, शुभसन्ध्या। तो गतदिने वयं बाणभट्टस्य जीवनचरित्रं पुनश्च तस्य कृतीनां सम्पर्के चर्चां कर्तुम् इष्टवन्तः, किन्तु तत्र टेक्निकल् समस्या आसीत्, अतः सत्रं प्रारम्भे एव 15 निमेषात् परमेव समाप्तं जातं। किन्तु सम्प्रति वयं बाणभट्टस्य जीवनचरित्रं पुनश्च तस्य कृतीनां सम्पर्के आमूलचूलमेव चर्चां कुर्मः एव। द्वितीयभागम् अस्ति। प्रथमभागे बाणभट्टस्य जीवनचरित्रं पुनश्च तस्य कृति इत्युक्ते कादम्बरी सम्पर्के तु वयम् आलोचनां कृतवन्तः आसन्। इदानीं केवलं तत्सम्बन्धीय ये प्रश्नाः सन्ति तान् प्रश्नान् केवलम् अत्र आलोचनां कुर्मः एव। तर्हि आरम्भं कुर्मः। द्वितीयभागः अस्ति। प्रथमभागः भवन्तः तत्र गत्वा द्रष्टुम् अर्हन्ति। अस्तु, क्षणमेकं। आरम्भं कुर्मः। इदानीं तत् यत्र अत्र ये खलु नूतनाः सन्ति ते सब्स्क्रैब् इत्यादिकं कर्तुं शक्नुवन्ति। तेन सहित नियुक्तिसम्पर्कीयसूचनाः प्राप्तुं यदि भवन्तः इच्छन्ति तर्हि भवन्तः इन्स्टाग्राम् मध्ये अनुकरणं कुर्वन्तु, संस्कृत मीडियम् इति अस्ति। पुनश्च PDF इत्यादिकं प्राप्तुं भवन्तः टेलिग्राम् मध्ये प्रविशन्तु एव। सामान्यरूपेण बाणभट्टस्य इत्युक्ते कादम्बरी सम्पर्के एव सामान्यरूपेण चर्चां कृत्वा अग्रे गच्छामः एव। बाणभट्टस्य ये कृतयः सन्ति तासु कृतिषु किं भवति, प्रसिद्धकृतिः या भवति सा भवति एव किमस्ति अस्माकं कादम्बरी इति। कादम्बरी इत्यस्य लेखकः भवति बाणभट्टः। कादम्बरी वास्तविकरूपेण एका का अस्ति, कथा भवति। एतदपि किञ्चित् स्मरणे स्थापयन्तु। एतदपि भागद्वयं भवति, खण्डद्वयं भवति। एकं भवति पूर्वार्धः, यस्य रचना स्वयमेव बाणभट्टः करोति। उत्तरार्धः इत्यस्य रचनां करोति तस्य पुत्रः एव भूषणभट्टः इति, स उत्तरार्धस्य एव रचनां करोति। यदि कादम्बरी सम्पूर्णं काव्यं वयं पश्यामः तत्र शृङ्गाररसस्य एव अधिकाधिकः प्रयोगः भवति एव। यदि एतद् उपजीव्यं कस्यचित् अस्ति इति पृच्छति चेत् तद् भवति एव बृहत्कथा। गूढान्यस्य यद् बृहत्कथा अस्ति ततः एतत् सर्वं गृहीतं भवति। यथा भवन्तः मेघदूतं पश्यन्ति, मेघदूते अपि किं भवति, ब्रह्मवैवर्तपुराणात् गृहीतं भवति केचन विषयाः। तथैव इति बहवः सन्ति एव। उदाहरणरूपेण भवन्तः अपि त्रिविक्रमभट्टस्य यद् नलचम्पू अस्ति तदपि भवति किम् अस्माकं महाभारतात् एव गृहीतं भवति। तथैव एतदपि गृहीतं भवति गूढान्यस्य बृहत्कथातः एव गृहीतं भवति। यदि कदाचित् प्रश्नः आगच्छति कादम्बरी इत्यत्र नायकः कः अस्ति इति, तर्हि तत्र उत्तरं भवति चन्द्रपीडः, यत्र तस्य अपरपि नाम भवति शूद्रकः इति, स तत्र नायकः भवति। नायिका का अस्ति इत्युक्ते तत्र भवति कादम्बरी स्वयमेव तत्र नायिका भवति। सः नायकविषये यदि कदाचित् प्रश्नः पृच्छति तर्हि वैशम्पायनः पुनश्च पुण्डरीकः इति भवति, सः नायिका भवति महेश्वता इति। एवं प्रकारेण अत्र सामान्य कादम्बरी इति काव्यस्य एव परिचयः भवति। इतोपि किञ्चित् यदि पश्यामः चेत् तत्र वैशिष्ट्यं किम् अस्ति, यथा मेघदूतं पश्यामः चेत् तत्र दूतस्य प्रेरणम् इति तत्र वैशिष्ट्यता आसीत्। तथैव अत्र वैशिष्ट्यता किम् अस्ति इति कदाचित् पृच्छति चेत् तत्र भवति जन्मत्रयस्य कथा। इत्युक्ते यः अत्र नायकः अस्ति तस्य पूर्वजन्म पुनश्च पूर्वजन्मानां विषये एव अत्र अधिकाधिकवर्णनम् अस्ति एव। जन्मत्रयस्य कथामेव अत्र वर्णनं भवति। कादम्बरी उत्तरार्धं यदि कः तत् रचनां करोति चेत् तद्भवति एव तस्य पुत्रः, बाणभट्टस्य पुत्रः भूषणभट्टः एव तद् रचनां करोति। तस्य मृत्युसम्पर्के अपि एका प्रसिद्धा कथा अस्ति। बाणभट्टस्य यदा मृत्युः भवति तदा एव सः तस्य पुत्रद्वयम् आसीत्, उभयोः आह्वानं कृत्वा वदति, अग्रे एकं शुष्कवृक्षं दर्शयित्वा वदति एव अग्रे किम् अस्ति इति पृच्छति। तदा तस्य यः ज्येष्ठपुत्रः अस्ति सः वदति एव एकः शुष्कवृक्षः अग्रे अस्ति इति, किन्तु तस्य यः कनिष्ठपुत्रः अस्ति सः वदति एव शुष्कवृक्षं विलसति अग्रे, एवं किमपि तस्य वाक्यम् आसीत्, किञ्चित् न स्मरामि। अनन्तरमेव भूषणभट्टः एव तत् कादम्बरी कथामेव प्रयच्छति एव एतत् समापयतु इति। यदि अत्र प्रमुखपात्राणां विषये पश्यामः तर्हि तत्र प्रमुखत्वेन भवति चन्द्रपीडः, कादम्बरी, पुण्डरीकः, महेश्वता, शूद्रकः, तारपीडः, विलासवती, शुकनाशः, मनोरमा, वैशम्पायनः, इन्द्रयूथः यदस्ति स तद् घोडा भवति। इत्युक्ते किम्, अश्वः इति वक्तुं शक्नुमः। पत्रलेखा यद् अस्ति सा भवति दासी भवति। परवर्तिसमये चाण्डालकन्या, सबरः, कपिञ्जलः, शुकः, हंसः, चित्ररथः एते सर्वे तत्र प्रमुखपात्राणि भवन्ति। एतत्तु सामान्यसंक्षेपेण एव वयं ज्ञातवन्तः एव। इदानीं प्रश्न उत्तराणां विषये सामान्यरूपेण चर्चां कुर्मः एव। ये केपि सम्प्रति पश्यन्तः सन्ति, यदि सम्भवति चेत् किञ्चित् लिङ्क् अपि स्वमित्रैः साकं शेर् कुर्वन्तु, येन सर्वेषाम् उपकारः भविष्यति एव। प्रश्नः अस्ति, पश्यन्तु। प्रथमः प्रश्नः अस्ति, संस्कृतसाहित्ये गद्यकाव्यं रचितृषु कः अग्रगण्यः? यदस्माकं संस्कृतसाहित्यम् अस्ति, संस्कृतसाहित्ये यदस्माकं गद्यसाहित्यं भवति, गद्यसाहित्यरचनाकारेषु अग्रगण्यः रचनाकारः कः अस्ति इति प्रश्नं करोति एव। दण्डी, बाणभट्टः, गूढान्यः अथवा धनपालः इति 4 विकल्पाः सन्ति। वदामः अत्र सम्यक् विकल्पः किं भवति।
पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति, बाणभट्ट इति भवति एव। बाणभट्ट एव किं भवति, अस्माकं गद्यसाहित्यस्य रचनाकारेषु एव एकः श्रेष्ठः रचनाकारः भवति एव। यदि पश्यामः चेत् बाणभट्टस्य कदाचित् कृतीनां विषये अपि प्रश्नः आगच्छति, अतः तु तस्य प्रमुखकृतिः या अस्ति सा भवति तु एव, अत्र संशयः नास्ति, कादम्बरी इति। इतोपि तेन सहितं चण्डीशतकम् इत्यपि तस्य अपरम् एकं प्रसिद्धं कृतिः भवति एव। चण्डीशतके इत्युक्ते तत्र शतमेव श्लोकाः सन्ति, यथा वयं नीतिशतकं भवतु अथवा शृङ्गारशतकं, तथैव तत्र शतकत्रये अपि तत्र चण्डीशतके अपि उल्लिखितः अस्ति। इतोपि तस्य पुनश्च यथा मया उक्तमेव, कादम्बरी इति एका कथा अस्ति। द्वितीयः भवति हर्षचरितं, हर्षस्य जीवनचरित्रं तत्र वर्णितं भवति, तद्भवति आख्यायिका। चण्डीशतकं तु एव मुक्तककाव्यम् अस्ति, इत्युक्ते स्व अनुभवम् आधारीकृत्य तद् लिखति। अन्ते अस्ति एव पार्वतीपरिणयः इति अपरमेकं नाटकम् अस्ति। इत्युक्ते चतस्रः एव तस्य कृतयः इति वक्तुं शक्नुमः। इतोपि बहूनां मतं यद्भवति, मुकुटताडितक इति अपि अपरम् एकमपि नाटकं तेन रचितम् इति। तद्वदेव परवर्ती बिन्दुः अस्ति, भवन्तः पश्यन्तु, कदाचित् प्रश्नः अपि भविष्यति। यथा बाणभट्टस्य विषये वयं चर्चां कृतवन्तः, कदाचित् अपि प्रश्नः आगमिष्यति, कः अस्ति, दण्डीविषये अपि। दण्डिनः अपि कृतित्रयमपि प्रसिद्धं भवति, यत् वयं जानीमः एव, दशकुमारचरितं तस्य एका कृतिः अस्ति। पुनश्च अपरमेकम् अलङ्कारशास्त्रे अपि तस्य प्रसिद्धा कृतिः भवति, काव्यादर्श इति। अपरमेका का कृतिः अस्ति, तद् भवन्तः कमेण्ट् मध्ये लिखन्तु एव। गूढान्वेषे तु वयं जानीमः एव, बृहत्कथा इति भवति, यत् बृहत्कथातः एव एषः कथा, एषा कथा अस्माकं कादम्बरी कथा गृहीता भवति। अस्तु, परवर्ती प्रश्नः अस्ति, पश्यन्तु, बाणभट्टः कस्य पुत्रः इति। कश्चन महत्त्वपूर्णप्रश्नः अस्ति एव, बाणभट्टः कस्य पुत्रः अस्ति इति। उत्तरम् अत्र वक्तुं शक्नुमः एव, किं सम्यक् उत्तरं भवितुमर्हति। पाशुपतस्य, अर्थपतेः, विश्वरूपस्य अथवा चित्रभानुः। गतदिने द्वितीयप्रश्ने एव अस्माकं सत्रं समाप्तमासीत् एव। बाणभट्टः कस्य पुत्रः अस्ति इति। पाशुपतस्य, अर्थपतेः, विश्वरूपस्य अथवा चित्रभानुः। सम्यक् विकल्पः किं भवति, भवन्तः वक्तुं शक्नुवन्ति एव। बाणभट्टः एतेषु कस्य पुत्रः आसीत् इति। सम्यक् एव, चित्रभानुः एव सः पुत्रः आसीत्। बाणभट्टः चित्रभानुः एव पुत्रः आसीत् एव। किम् अस्ति अत्र, बाणभट्टः न सहित इतोपि तस्य भ्राताद्वयमपि भवति एव। परवर्ती प्रश्नः पश्यामः, एतेषु किं बाणभट्टेन न रचितं, न विरचितं। कादम्बरी अथवा हर्षचरित अथवा पार्वतीपरिणयम् अथवा मेघदूतं। नास्ति अत्रापि कस्यचित् अपि संशयः, यथा वयं सरलेन एव जानीमः एव। तस्य तु यथा चतस्रः कृतयः सन्ति, यथा एकम् अस्ति कादम्बरी कथा, आख्यायिका भवति हर्षचरितं, मुक्तककाव्यमस्ति चण्डीशतकम्, अपरमेकम् अस्ति पार्वतीपरिणयम् इति यद् नाटकम् अस्ति एव। अतः एतत्सु एव यद् किमपि अवशिष्टं भवति तद् भवति मेघदूतम् इति। मेघदूतं भवति एकं किम् अस्ति, खण्डकाव्यं, गीतिकाव्यं, दूतकाव्यं भवति, यस्य रचना करोति एव स्वयं कालिदासः इति। अस्ति कश्चित् वाक्विशेषः इति एव यद् वाक्यम् अस्ति, तत्र कश्चित् इति पदम् आधारीकृत्य एव मेघदूतस्य रचना भवति। मेघदूतस्य विषये सम्पूर्णम् अन्यमेकं सत्रमस्ति, तद्गत्वा भवन्तः द्रष्टुमर्हन्ति। अत्र चर्चां न कुर्मः एव। मेघदूतम् इति कदाचित् उपजीव्यकाव्यं किम् अस्ति इत्युक्ते, ब्रह्मवैवर्तपुराणात् केचन विषयाः गृहीताः भवन्ति इति भिन्नविषयाः सन्ति। अधिकं मेघदूतविषये चर्चां न कुर्मः। परवर्ती प्रश्नं पश्यामः, चण्डीशतकं केन विरचितम्। अत्यन्तं सरलं प्रश्नः अस्ति एव। चण्डीशतकस्य रचनाकारकः अस्ति इति दण्डी, कालिदासः, बाणभट्टः अथवा भवभूतिः। चत्वारः एवं विकल्पाः सन्ति। चण्डीशतकस्य रचनाकारः कः अस्ति इति। अत्यन्तं सरलः प्रश्नः, संशयः न कस्यचित् भवेत् एव। चण्डीशतकस्य रचनाकारः भवति एव स्वयं बाणभट्टः इति। अत्र 100 श्लोकाः सन्ति। अपरमेकम् अत्र महत्त्वपूर्णं किम् अस्ति, एतत् किं भवति, अस्माकं मुक्तककाव्यं भवति। एतदपि किञ्चित् स्मरणे स्थापयन्तु। यत् चण्डीशतकं भवति तदपि अस्माकम् एकं मुक्तककाव्यम् अस्ति। मुक्तकं यत् मुक्तककाव्येषु भवन्तः जानीयात् एव, यथा नीतिशतकम् अस्ति, एकं मुक्तककाव्यम् अस्ति। नीतिशतकस्य रचनाकारः भवति भर्तृहरिः एव। तथैव अपरमपि एकं काव्यं भवति, यद् भवति वैराग्यशतकं, शृङ्गारशतकम्। एते सर्वे अपि किं भवन्ति, मुक्तककाव्यानि भवन्ति एव। दण्डीनां तु विषये तु वयं पूर्वमेव चर्चां कृतवन्तः एव। कालिदासस्य विषये चर्चां कुर्मः चेत् तत्र 7 कृतयः भवन्ति, यथा 7 कृतिषु महाकाव्यद्वयं, खण्डकाव्यद्वयं, नाटकत्रयम्, एवं प्रकारेण तत्र संश्लिष्टाः भवन्ति एव। परवर्ती विषयः अस्ति, भवन्तः द्रष्टुमर्हन्ति, अपरः एकः विषयः अस्ति भवभूतिः इति। भवभूतिः अपि संस्कृतसाहित्यक्षेत्रे तस्यापि योगदानम् अत्यन्तं महत्त्वपूर्णं भवति। तस्यापि किं भवति, कृतित्रयं भवति। एकमस्ति मालतीमाधवं, परवर्ती समये भवति महावीरचरितम्,
पुनश्च अस्ति उत्तररामचरितम्। इत्युक्ते प्रथमं यदस्ति मालतीमाधवं तद्भवति एकं प्रकरणम्, अपरद्वयं यथा महावीरचरितम् उत्तररामचरितम्, एतद्वयं किं भवति, नाटकं भवति एव। चर्चा जाता एव। परवर्ती प्रश्नं प्रति गच्छामः। चण्डीशतकम् एकं कीदृशं काव्यम् इति प्रश्नम् अत्र करोति। यत् चण्डीशतकम् अस्ति तत् कीदृशं काव्यम् इति, गीतिकाव्यम् अथवा गद्यकाव्यं, पद्यकाव्यम् अथवा खण्डकाव्यं। वदामः अत्र सम्यक् विकल्पः किं भवति। चण्डीशतकं यद् अस्ति तत् कीदृशं काव्यम् इति, गीतिकाव्यं, गद्यकाव्यम् अथवा पद्यकाव्यम् अथवा खण्डकाव्यं। चत्वारः विकल्पाः सन्ति। वदामः अत्र किं सम्यक् विकल्पः भवति इति। अत्र न कस्यचित् अपि संशयः भवेत् एव। चण्डीशतकम् एकं कीदृशं काव्यम् इत्युक्ते तत्तु वयं जानीमः सर्वे एव, चण्डीशतकम् एकं भवति गद्यकाव्यम् इति। परवर्ती प्रश्नं प्रति गच्छामः। चण्डीशतके श्लोकसङ्ख्या का इति अत्र प्रश्नं करोति एव। यदि अस्माकं चण्डीशतकम् अस्ति तत्र, क्षम्यतां, चण्डीशतके श्लोकसङ्ख्या का इति एकं प्रश्नं करोति एव। 60, 70 अथवा 80 अथवा 100, एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। भवन्तः अपि वक्तुम् अर्हन्ति एव चण्डीशतके कति श्लोकाः सन्ति इति। सम्यक् विकल्पः अत्र भवति 100 श्लोकाः सन्ति इति। क्षम्यताम्, अत्र एकं कीदृशं काव्यम् इत्युक्ते तत् किं भवति, गीतिकाव्यम् इति। मया तु गद्यम् इति कदाचित् उक्तमेव। तत् कीदृशं काव्यम् इत्युक्ते गीतिकाव्यम् एकं भवति। अस्तु, परवर्ती प्रश्नः अस्ति। पार्वतीपरिणयम् एकं किम् अस्ति। पार्वतीपरिणयस्य रचनाकारः भवति बाणभट्टः इति। पार्वतीपरिणयम् इति कीदृशम् एकं किम् अस्ति एव, गद्यकाव्यं, नाटकं, पद्यकाव्यम् अथवा खण्डकाव्यम् इति चत्वारः विकल्पाः सन्ति एव। वदामः एकं किम् अस्ति भवति एव अत्र सम्यक् विकल्पः। पार्वतीपरिणयम् एतद् अस्माकम् एकं नाटकं भवति एव। परवर्ती प्रश्नः अस्ति। मुकुटपतितं, मुकुटपतितम् एकं किम् अस्ति, गद्यकाव्यं, नाटकम् अथवा पद्यकाव्यम् अथवा चम्पू इति। चत्वारः विकल्पाः सन्ति एव। मुकुटपतितम् इति एकं किम् अस्ति। मुकुटपतितस्य अपि रचनाकारः भवति बाणभट्टः एव। एतदपि किम् अस्ति, अस्माकम् एकं नाटकम् अस्ति एव। नाटकद्वयम् अस्ति, पार्वतीपरिणयम्, अपरम् एकम् अस्ति मुकुटपतितम् इति। अपरम् एकम् अस्ति कथा अस्ति, सा कथा भवति कादम्बरी इति। एका आख्यायिका अस्ति, तत् इत्युक्ते गद्यकाव्यमेव। एका कथा भवति कादम्बरी, अपर एकम् अस्ति आख्यायिका, तद्भवति हर्षचरितम् इति। अपरमेकं पद्यकाव्यम् अथवा गीतिकाव्यं भवति, यद्भवति चण्डीशतकम् इति। इत्युक्ते सर्वेषु क्षेत्रेषु तस्य प्रवेशः अस्ति एव, केवलं चम्पूम् इति त्यक्त्वा एव। हर्षचरितम् एका का अस्ति, कथा, आख्यायिका, गल्यम् इत्युक्ते गल्पम् इति। तत्र अस्माकं यद् टैपिङ्ग् गणः अस्ति सः किञ्चित् दोषः एवं करोति एव। गल्पम् अथवा खण्डकाव्यं पश्यामः चेत् तत्र हर्षचरितं वास्तविकरूपेण किं भवति, हर्षस्य एव इत्युक्ते जीवनवृत्तान्तम् अत्र वर्णनं भवति। अतः हर्षचरितम् एकं भवति अस्माकम् आख्यायिका भवति एव। तत् किञ्चित् स्मरणे स्थापयन्तु। हर्षचरितस्य रचनाकारः अस्ति बाणभट्टः एव। पुनश्च एतदपि किञ्चित् स्मरणे स्थापनीयं भवति यत् बाणभट्टस्य कथा का अस्ति इत्युक्ते कादम्बरी भवति, किन्तु बाणभट्टस्य आख्यायिकग्रन्थः किम् अस्ति इत्युक्ते तद्भवति हर्षचरितम् इति। परवर्ती प्रश्नः अस्ति, पश्यन्तु। हर्षचरितस्य मुख्यनायकः कः। हर्षचरितस्य वयं जानीमः, तत्र हर्षचरितम् इति आख्यायिकायां मुख्यनायकः कः अस्ति इति प्रश्नं करोति एव। श्रीहर्षः, बाणभट्टः, अशोकः अथवा हर्षवर्धनः। पश्यामः चेत् अत्र सम्यक् विकल्पः भवति हर्षवर्धनः इति। हर्षवर्धनः भवति हर्षचरितस्य एव मुख्यनायकः इति। अस्तु, अग्रे परवर्ती प्रश्नं प्रति गच्छामः। केचन हर्ष इत्युक्ते श्रीहर्षं चिन्तयन्ति, किन्तु श्रीहर्ष अत्र न भवति। हर्ष इत्युक्ते अत्र हर्षवर्धनमेव बोधयति। श्रीहर्ष एकः महान् कविः अस्ति एव। परवर्ती अस्ति एव, हर्षचरिते कति उच्छवासाः सन्ति। षड्, क्षम्यताम्, अत्र पक्षे इति कथं लिखन्ति, षड्, पञ्च, सप्त अथवा 8, चत्वारः विकल्पाः सन्ति एव। यद् हर्षचरित्रम् अस्ति, हर्षचरितम् इति आख्यायिका अस्ति, तत्र उच्छवासानां संख्या का अस्ति इति तत्र प्रश्नं करोति एव। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति, 8 उच्छवासाः सन्ति एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु। संस्कृतगद्यजगति किं सर्वश्रेष्ठं गद्यकाव्यम् अस्ति। यदस्माकं संस्कृतसाहित्यक्षेत्रम् अस्ति, तत्र सर्वश्रेष्ठं गद्यकाव्यं किम् अस्ति इति प्रश्नं करोति एव। दशकुमारचरितं, कादम्बरीकथा, कथासरितसागर अथवा चण्डीशतकम्, एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव।
यथा वयं जानीमः दशकुमारचरितं यद् भवति दण्डिनः एव तद् कृतिः भवति। परवर्तिसमये अस्ति कादम्बरी भवति बाणभट्टस्य कृतिः, तथैव चण्डीशतकमपि तस्यैव कृतिः भवति। अत्र प्रश्नस्य उत्तरं यदि पश्यामः संस्कृतगद्ये जगति सर्वश्रेष्ठं गद्यकाव्यं किम् इत्युक्ते तत्र सर्वश्रेष्ठं गद्यकाव्यं भवति कादम्बरी इति। किम् अस्ति? सम्यक् विकल्पः भवति कादम्बरी इति। कथासरित्सागरम् एतस्य रचनाकारः कः अस्ति? तद् भवन्तः कामेण्ट् मध्ये वदन्तु एव। अग्रे तस्य उत्तरम् अहमपि वदामि एव। परवर्ती प्रश्नः अस्ति कादम्बरी गद्यकाव्यं केन विरचितं? कादम्बरी यद् भवति कथासाहित्यं भवति, गद्यकाव्यम् अस्ति, तस्य रचनाकारः कः अस्ति इति प्रश्नं करोति एव। बाणभट्टः, दण्डी, क्षेमेन्द्रः अथवा कालिदासेन। कालिदासस्य तु यः कृतयः सन्ति यथा महाकाव्यद्वयम्, एकमस्ति रघुवंशम् इति, अपरमेकमस्ति कुमारसम्भवं। तत्र तु न भवति एव, नाटकत्रयमपि भवति, तत्रापि नास्ति एव अभिज्ञानशाकुन्तलं, मालविका, अग्निमित्रं, क्षम्यतां विक्रम उर्वशीयम्। अनन्तरम् इतोपि तस्य काव्यद्वयम् अस्ति, खण्डकाव्यम्, एकमस्ति ऋतुसंहारः, अपरमेकमस्ति मेघदूतम् इति। तद्वदेव अत्र क्षेमेन्द्र इति आगच्छति। क्षेमेन्द्रस्य अपि तद् प्रसिद्धं त्रयं भवति, यथा रामायणमञ्जरी इति अस्ति, भारतमञ्जरी इति अस्ति, पुनश्च तस्य सर्वासु कृतिषु प्रमुखया प्रसिद्धा कृतिः अस्ति सा भवति एव बृहत्कथामञ्जरी इति। यतः क्षेमेन्द्रस्य अपि गद्यकाव्येषु तथा प्रवेशः न भवति। यतः अत्र सम्यक् विकल्पः यदि किम् अस्ति इति पृच्छति चेत् तत्र भवन्तः निस्सन्देहेन वक्तुम् अर्हन्ति कादम्बरी इति गद्यकाव्यं केन विरचितम् इत्युक्ते बाणभट्टद्वारा एव रचितं भवति एव। परवर्ती प्रश्नं पश्यन्तु कादम्बर्यां कः मुख्यनायकः? कादम्बरी यद् नाटकमस्ति तत्र कादम्बरी कथायां मुख्यनायकः कः अस्ति इति। उदयनः, दुष्यन्तः, शूद्रकः अथवा चन्द्रपीडः। उदयन अथवा किं दुष्यन्तः तु न भवति, यतोहि उदयनस्य प्रसङ्गः भिन्नः अस्ति, दुष्यन्तस्य प्रसङ्गः आगच्छति अभिज्ञानशाकुन्तले। अतः सम्यक् अत्र उत्तरं किं भवति? चन्द्रपीडः इति भवति एव कादम्बरी इति नाटकस्य एव मुख्यनायकः इति। परवर्ती प्रश्नं पश्यन्तु कादम्बर्यां वर्णितः कः जाबाली महर्षेः शिष्यः आसीत्? यदि कादम्बरीं भवन्तः कथां पठितवन्तः तर्हि तु सम्यक् अस्ति। कादम्बरी कथायां यद् जाबाली महर्षेः शिष्यः एतेषु कः भवति? शूद्रकः, सुकनाशः, वैशम्पायनः अथवा हरितः इति। सम्यक् विकल्पः किम् अस्ति भवन्तः अपि वक्तुम् अर्हन्ति। अत्र एतेषु कः एव भवति? कादम्बर्यां जाम्बली महर्षेः शिष्यः भवति एव। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? हरितः इति भवति एव जाम्बली महर्षेः शिष्यः एव। कादम्बरी गद्यकाव्यद्वये नायिके स्तौते। कादम्बरी इति नाटकं वयं पश्यामः तत्र नायिकाद्वयं भवति, तत्र द्वयोः नायिकेः नाम किम् इति अत्र प्रश्नं करोति एव। कादम्बरी महेश्वता अथवा कादम्बरी पत्रलेखा, कादम्बरी चित्रलेखा, कादम्बरी महामाया। यदा सत्रम् आरम्भसमये एव मया तत्र स्पष्टरूपेण उक्तवान् एव। अत्र नायकः कः भवति, नायिका का भवति, सः नायकः कः अस्ति, सः नायिका का अस्ति इत्यादि विषये मया उक्तमेव। अतः तदनुगुणम् अत्र सम्यक् विकल्पः किं भवति? कादम्बरी गद्यकाव्ये ये अस्माकं भवति द्वे नायिके भवन्ति ते भवन्ति कादम्बरी पुनश्च अपरा एका अस्ति महेश्वता इति। परवर्ती प्रश्नं पश्यामः। तेव कादम्बर्यां मुख्यरसः अस्ति हास्यरसः, शृङ्गाररसः, रौद्ररसः, वीररसः। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? कादम्बरी यदि कथां वयं पश्यामः अत्र अस्माकं मुख्यरसः कः भवति इत्युक्ते अत्र मुख्यरसः भवति शृङ्गाररसः एव। अत्र सम्यक् विकल्पः भवति शृङ्गाररसः, द्वितीयविकल्पः एव। शृङ्गाररसस्य एव अधिकाधिकः अत्र प्रयुक्तः भवति एव। परवर्ती प्रश्नः अस्ति कादम्बर्यां मङ्गलाचरणे कः छन्दः प्रयुक्तः भवति? कादम्बरी यदस्ति तत्र मङ्गलाचरणे कस्य छन्दस्य अधिकाधिकप्रयोगः भवति? वसन्ततिलकः, अनुष्टुप्, वंशस्थ अथवा आर्या। कियत् दिनात् परं वयं छन्दानां विषये अपि छन्दशास्त्राणां विषये अपि चर्चां प्रारब्धं कुर्मः एव, यतोहि PGT निमित्तम् अत्यन्तं महत्त्वपूर्णं भवति। किन्तु PGT अपेक्षा अस्माकं लक्ष्यम् एतत् अस्ति यद् RST समाप्ते परं PGT विषये चर्चां कुर्मः इति। अतः RST परीक्षायाः परमेव वयं PGT सन्दर्भे एव आलोचनां कुर्मः एव। अस्तु कादम्बर्यां मङ्गलाचरणे कः छन्दः अधिकाधिकः प्रयुक्तः भवति? वसन्ततिलकः, अनुष्टुप्, वंशस्थ अथवा आर्या। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? कादम्बरी मङ्गलाचरणे अनुष्टुप् छन्दस्य एव प्रयोगः भवति एव। परवर्ती प्रश्नः अस्ति कादम्बरेः कथा अस्ति कल्पनाप्रस्तुतम्, ऐतिहासिकं, धार्मिकम् अथवा सामाजिकं?
चत्वारविकल्पाः सन्ति। कादम्बरी यत् कथा अस्ति सा कथा कीदृशा कथा इत्युक्ते कल्पना प्रस्तुतमस्ति अथवा ऐतिहासिकम् अस्ति, धार्मिकम् अस्ति अथवा सामाजिकम् अस्ति। एतस्य उपजीव्यं काव्यं किम् अस्ति? गूढान्यस्य बृहत् कथातः सङ्गृहीतः भवति। अतः यथा कथा सम्पूर्णमेव किं भवति कल्पनायुक्तम् आसीत्, अतः अत्र कल्पना प्रस्तुतमेव इयं कथा एव आसीत्। अतः सम्यक् विकल्पः अत्र किं भवति? कादम्बरेः या कथा अस्ति सा कथा भवति कल्पना प्रस्तुतम् इति। ऐतिहासिकम् इत्युक्ते कस्यचित् जीवनसन्दर्भे भवति चेत् तद्भवति आख्यायिका इति आगच्छति एव। परवर्ती प्रश्नः अस्ति, पश्यन्तु 20 प्रश्नः। कादम्बरी इति शब्दस्य अर्थं किं भवति? अम्बरः, सुरा, अमृतः अथवा विषम् इति। चत्वारः विकल्पाः सन्ति एव, भवन्तः अवगन्तुम् अर्हन्ति कादम्बरी इति शब्दस्य अर्थं किम् अस्ति। यथा अम्बरः इत्युक्ते अत्र आकाश इति शब्दं बोधयति, सुरा इत्युक्ते मद्यम् इति दर्शयति, अमृत इत्युक्ते अमृतं, विषम् इत्युक्ते विषं दर्शयति। अतः सम्यक् विकल्पः किं भवति? कादम्बरी इति शब्दस्य अर्थं किम् इति केषुचित् स्थानेषु साक्षात्कारसमये अपि पृच्छन्ति एव। कादम्बरी इति शब्दस्य को अर्थः इति। अतः कादम्बरी इति नाम शब्दस्य अर्थम् आगच्छति एव सुरापानम् इति। सुरा इति अत्र सम्यक् भवति एव। अम्बरं तु न भवति, अमृतम् अपि इति अपि शुद्धं न भवति। अमृतम् इत्युक्ते अमृतसम्पर्के अत्र न कुत्रचित् अपि उल्लिखितः भवति। विषम् इति अपि अशुद्धं भवति। अतः सम्यक् विकल्पः किम् अस्ति? सम्यक् अत्र भवति कादम्बरी इति शब्दस्य अत्र अर्थं भवति सुरा इति, सुरामद्यम् इति दर्शयति एव। अस्तु, परवर्ती प्रश्नं पश्यामः। परवर्ती प्रश्नः अस्ति, कादम्बरी ग्रन्थस्य विधा अस्ति नाटकं, कथाकाव्यं, मुक्तककाव्यं अथवा महाकाव्यं। पश्यामः चेत् अत्र किं भवति? कादम्बरी ग्रन्थं यदि कीदृशम् एकं किं काव्यं भवति इत्युक्ते अत्र भवति एतत् किं वास्तविकरूपेण भवति एकं कथाकाव्यं भवति। एकविंशति प्रश्नस्य उत्तरं भवन्तः अवगन्तुम् अर्हन्ति। कादम्बरी क्षम्यतां, सी विकल्प कथाकाव्यं भवति। अत्र किं वदति? कादम्बरी एकं कीदृशम् इत्युक्ते तत्र कथाकाव्यं भवति, कथायुक्तमेव अस्ति। बृहत् कथा, गूढान्यस्य बृहत् कथातः एव सङ्गृहीतः अस्ति। एतदेकं किं भवति? कथाकाव्यमेव भवति। मुक्तककाव्यं किम् अस्ति? बाणभट्टस्य रचितेषु मुक्तककाव्यम् इत्युक्ते चण्डीशतकं भवति एकं मुक्तककाव्यमेव। महाकाव्यं तु न किमपि अस्ति, महाकाव्यं भवति पञ्चमहाकाव्यानि सन्ति, यथा भवन्तः जानन्ति एव। एकं तु अस्ति, द्वयं भवति, रघुवंशं, कुमारसम्भवं, द्वयम् अभवत् एव किम् अस्माकं कालिदासस्य। परवर्तिसमये अस्ति भारवे गिरितार्जुनीयं भवति, शिशुपालवद्धं भवति। अपरमेकं किम् अस्ति महाकाव्यं, तद् भवन्तः अग्रे कमेण्ट् बाक्स् मध्ये वदन्तु एव। परवर्ती प्रश्नं पश्यन्तु। 22 प्रश्नः अस्ति, बाणस्य कृते बाणी बाणो बभूव इति कः कथयत्? एतत् किञ्चित् सम्यक् रूपेण स्मरन्तु एव। एतादृशानि वाक्यानि नैकवारमेव परीक्षासु आगच्छति एव। बाणस्य कृते केन उक्तं यत् बाणी बाणो बभूव इति? चत्वारः विकल्पाः सन्ति। गोवर्धनाचार्यः, धनाचार्यः, रामानन्दाचार्यः अथवा धर्माचार्यः। चत्वारः विकल्पाः सन्ति। अत्र सम्यक् विकल्पः किं भवति भवन्तः अत्र वक्तुं शक्नुवन्ति एव। बाणस्य कृते बाणी बाणो बभूव इति केन उक्तम् इति? गोवर्धनाचार्य, धनाचार्य, रामानन्दाचार्य अथवा धर्माचार्य। पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? गोवर्धनाचार्य एव वदति अत्र बाणी बाणो बभूव इति। केवलम् एतदिति नास्ति, इतोपि तस्य कृते बहूनि वाक्यानि इत्युक्ते उपाधि इति वक्तुं शक्नुमः, तेनापि प्राप्तमेव। तेषां सम्पर्के सामान्यरूपेण अहं वदामि, तद् यदि सम्भवति चेत् भवन्तः तद् लिखन्तु। अन्यथा तु तद् सर्वम् अहं पूर्वमपि तद् अस्माकं यदस्ति चर्चासत्रे स्थापितवान् आसमेव। यथा भाष्यवाणी कविचक्रवर्ती इति हर्षवर्धनेन उक्ता, बाणस्तु पञ्चाननः इति सी चन्द्रदेवेन उक्तं, तथैव गद्यसम्राट् इति बलदेव उपाध्यायद्वारा सम्मानं प्राप्तं। इतोपि तु बहूनि सन्ति एव। यथा गद्यकवीनां निकषं वदन्ति इति अपि तत्र तस्य कृते अपि आलोचकाः वदन्ति। अतः एतत् सर्वं किम् अस्ति? प्रशस्ति, तस्य उपाधि भवति। इतोपि तत्र विषयक यद् काव्यं श्लोकरूपेण वर्णितम् अस्ति, तेषु एकमेकं वदामि। यथा प्रसिद्धं यदस्ति तदेव केवलं भवता पुरस्तात् एव स्थापयामि। यथा किमत्र तु दृश्यते, तथा कादम्बरी सहोदर्यं सुधया वै बुधे हृदि हर्षाख्यैकतया शातिं बाणो अब्धिरीव लब्धवान् इति धनपालः वदति तिलकमञ्जरी मध्ये। एतादृशानि बहूनि किं तद् वाक्यानि भवन्ति, ये उक्तवन्तः। एतेषां विषये कदाचित् अपरस्मिन् सत्रे चर्चां कुर्मः एव। परवर्ती प्रश्नं गच्छामः। बाणस्तु पञ्चाननः इति कः कथयत्?
अपरं कश्चन महत्त्वपूर्णप्रश्नः अस्ति, बाणः तु पञ्चाननः, एतद् वाक्यं कः वदति? गोवर्धनाचार्यः, श्रीचन्द्रदेवः अथवा श्रीरामदेवः अथवा बालदेवः इति चत्वारि विकल्पाः सन्ति एव। वक्तुं शक्नुमः एव। बाणस्तु पञ्चाननः इति केन अकथयत्? पश्यामः चेत् तत्र सम्यक् विकल्पः किं भवति? बाणस्तु पञ्चाननः इति तस्य कृते नाम कः उपाधिं ददाति इत्युक्ते श्री चन्द्रदेवः एव अत्र तस्य कृते किं भवति? उपाधि ददाति एव। परवर्ती प्रश्नः अस्ति, सुकना उपदेशः कः उपदिशति? सुकनासु उपदेश, क्षम्यतां किञ्चित् उच्चारणे समस्या भवति एव। सुकनासु उपदेशे कः उपदिशति? चन्द्रपीडः, तारापीडः, सुकनास अथवा वैशम्पायनः। चत्वारि विकल्पाः सन्ति एव। सुकनासु उपदेशे कः उपदिशति? चन्द्रपीड, तारापीड, सुकनास अथवा वैशम्पायनः। अत्र सम्यक् विकल्पः किं भवति? भवन्तः अपि वक्तुम् अर्हन्ति एव। सुकनासु उपदेशे कः उपदिशति? तत्र प्रश्नं दृष्ट्वा भवन्तः ज्ञातुं शक्नुवन्ति। सुकनास इत्युक्ते अत्र मुख्यः भवति सुकनास एव, सुख उपदेशं ददाति। परवर्ती प्रश्नः अस्ति, सुकनास कम् उपदिशति? चन्द्रपीडं, तारापीडं, सुकनासं, वैशम्पायनम्। एतत् कदापि न सम्भवति यत् सुकनास आत्मनमेव उपदेशं दास्यति, तत् तृतीयविकल्पः शुद्धं भवति। अत्र सुकनास कम् उपदेशं ददाति इत्युक्ते सुकनास चन्द्रपीडमेव उपदेशं ददाति। अतः अत्र सम्यक् विकल्पः किं भवति? प्रथमविकल्प एव। सुकनासः कम् उपदिशति इत्युक्ते सुकनास चन्द्रपीडम् एव उपदिशति इति सम्यक् विकल्पः भवति एव। परवर्ती प्रश्नं पश्यामः। क्षम्यतां, 26 प्रश्नः। सुकनास उपदेशः इति पदे समासः अस्ति। सुकनास उपदेशः इति यत् पदम् अस्ति तत्र समासः किं भवति? अव्ययभावः, बहुव्रीहि, द्वन्द्वः अथवा तत्पुरुषः। एवं प्रकारेण चत्वारि विकल्पाः सन्ति। किं सम्यक् उत्तरं भवितुमर्हति भवन्तः वक्तुं शक्नुवन्ति एव। सुकनास उपदेशः इत्यत्र समासः कः भवति? अव्ययभावसमासः, बहुव्रीहिसमासः, द्वन्द्वसमासः अथवा तत्पुरुषसमासः। सम्यक् विकल्पः किं भवति? भवन्तः वक्तुम् अर्हन्ति एव। अस्तु, सम्यक् विकल्पः अत्र भवति। सुकनास उपदेशे यद् पदमस्ति तत्र समासः भवति अस्माकं बहुव्रीहिसमासः। एतत् किञ्चित् स्मरणे स्थापयामः। सुकनास उपदेशे इति पदे समासः भवति अस्माकं बहुव्रीहिसमासः इति। अस्तु, परवर्ती प्रश्नं गच्छामः। सुकनास उपदेशस्य आधारग्रन्थः कः अस्ति? दशकुमारचरितं, शिवराजविजयं, कादम्बरी अथवा रामायणः। यद् सुकनास उपदेशः इति ग्रन्थम् अस्ति, ग्रन्थम् इति न वदामः, काव्यं भवति, तत्र आधारग्रन्थः किम् अस्ति? दशकुमारचरितं, शिवराजविजयम् अथवा कादम्बरी अथवा रामायणं। सम्यक् विकल्पः किं भवति? भवन्तः वक्तुं शक्नुवन्ति एव। सुकनास उपदेशस्य आधारग्रन्थः भवति अथवा आधारकाव्यं भवति कादम्बरी एव। कादम्बरी मध्ये भवन्तः सुकनास उपदेशम् एव प्राप्तुं शक्नुवन्ति एव। अतः सम्यक् विकल्पः भवति कादम्बरी इति। कदाचित् प्रश्नः आगमिष्यति एव, दशकुमारचरितम् इत्यस्य रचनाकारः कः अस्ति इति। तत्तु दशकुमारचरितं तु वयं जानीमः एव। दशकुमारचरितं भवति दण्डिनः कृतिः भवति एव। दण्डिनः यद् कृतिः भवति तेषु एव भवति एकं किं दशकुमारचरितम् अपरमेकम् अलङ्कारशास्त्रं भवति, तद्भवति एव काव्यादर्शम् इति। अत्र रामायणं स्थाने रामायणः इति अभवत्। रामायणं तु वाल्मीकेः कृतिः जानीमः एव। परमेकं विषयमस्ति शिवराजविजयम् इति। शिवराजविजयस्य रचनाकारः भवति श्री अम्बिकादत्तव्यासः इति। तस्य व्याख्याकारः कश्चन इति पृच्छति चेत् कदाचित् भवन्तः वक्तुम् अर्हन्ति एव, देवनारायणमिश्र इति तत्र व्याख्याकारः भवति। सुकनासः कः आसीत् इति? मन्त्री आसीत्, राजा आसीत्, दरबारी आसीत् अथवा पुरोहितः आसीत्? यः सुकनास उपनिषद् इति पठामः तत्र सुकनास इति कः अस्ति इत्यत्र प्रश्नं करोति एव। सम्यक् विकल्पः किं भवितुमर्हति? भवन्तः वक्तुं शक्नुवन्ति एव। सुकनास इत्यत्र सुकनासः कः भवति इति प्रश्नं करोति एव। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? सुकनास उपदेशे सुकनास एकः मन्त्री अस्ति एव। परवर्ती प्रश्नं पश्यामः। अजलस्नानं कथ्यते। अजलस्नानं किं कथ्यते? धूपस्नानं, मन्त्रस्नानं, गुरूपदेशरूपी स्नानम् अथवा मानसिकस्नानं। चत्वारि विकल्पाः सन्ति एव। अजलस्नानम् इत्युक्ते अत्र अजलस्नानस्य को अर्थः इति पृच्छति एव। धूपस्नानं, मन्त्रस्नानं, गुरु उपदेशरूपी स्नानम् अथवा मानसिकस्नानं। पश्यामः चेत् अत्र सम्यक् विकल्पः किं भवति? अजलस्नानम् इत्युक्ते अत्र भवति गुरूपदेशरूपी स्नानम् इति। क्षम्यतां, परवर्ती प्रश्नः अस्ति, पश्यन्तु। पातालगुहेव तमो बहुला कः? युवावस्था, लक्ष्मी, स्त्री अथवा कोऽपि नास्ति। अन्तिमप्रश्नः अस्ति इति भवति एव। अत्र पृच्छति एव, पातालगुहेव तमो बहुला कः? अत्र
किं भवति सम्यक् विकल्पात् चेत् अत्र सम्यक् विकल्पः भवति एतद् वाक्यं कथितं भवति लक्ष्मेः कृते एव अतः सम्यक् विकल्पः भवति लक्ष्मी इति। मित्राणि एतदेव अद्यतनसत्रमासीत् यत्र वयं प्रायः कादम्बरीविषये सम्यक् रूपेण चर्चां कृतवन्तः। पुनः अग्रे इतोपि मिलामः। तावत्पर्यन्तं विरमामि। जयतु भारतं वद संस्कृतं वन्दे मातरं। यदि सम्यक् सत्रं यदि सम्यक् आसीत् तर्हि स्वमित्रैः सह एतद् शेर् इत्यादिकमपि कर्तुं शक्नुवन्ति। विरमामि। शुभरात्रि।